नमस्कारः मित्राणि, अहम् अस्मि मौमिता हाजरा। अहं कान्लामहाविद्यालयस्य शिक्षकः, शिक्षणविभागस्य प्रशिक्षणार्थी। अद्यतनविषयः समाजस्य बान्धवः। श्रेणी अष्टमी। अहं समाजे वसामः, अर्थात् वयं सर्वे जनाः समाजस्य अतीव निकटः। समाजस्य विभिन्नाः सदस्याः विभिन्नेषु कार्येषु लिप्तवन्तः, अर्थात् कोऽपि कुम्भकारः, कोऽपि धीवरः, कोऽपि सङ्गीतज्ञः इत्यादयः कार्ये लिप्तवन्तः। ते सर्वे अस्माकं मित्राणि। कारणस्वरूपेण अस्माकं विभिन्नेषु कार्ये साहाय्यं करोति। किमपि भावेन वयं तर्हि अस्माकं साहाय्यं करोति। पश्यतु, कृषकाः कृषिकार्यं कुर्वन्ति। कस्मिन् भावेन कृषिकार्यं कुर्वन्ति? पश्यतु, तेन कठोरश्रमेण खाद्यद्रव्याणि उत्पादयन्ति। तानि खाद्यशस्यानि भुक्त्वा वयं जीवामः। तन्तुवायः किं करोति? तन्तुवायः वस्त्रं वयति। तेन वस्त्रेण अस्माकं शरीरम् आच्छाद्य तत् ग्रीष्मशैत्यप्रकोपात् रक्षामः। एतत् कः? कोऽपि जानाति वा? अहं वदामः, एतत् घटः। किं सहित निर्मितवानः एतस्मिन् घटः? मृत्तिका दारेण निर्मितवानः। कः निर्मितवानः? अस्तु, कुम्भकारः निर्मितवानः। तर्हि अहं का वक्तव्यम्? कुम्भकारः कुम्भं करोति। अस्माकं गृहे मृत्तिका निर्मित पात्रो विभिन्नेषु कार्ये व्यवहारं करोति। एतत् कः? एतत् लोहद्रव्याणि। कः निर्मितवानः? कुम्भकारः। अर्थात् लोहकारः विविधानि लोहद्रव्याणि करोति। लोहद्रव्याणि अस्माकं गृहे विभिन्नकार्ये व्यवहारः करोति। अद्य चित्रे कः पश्यतु? स्वर्णः, अर्थात् स्वर्णनिर्मित अलङ्काराणि अहं पश्यामः। कः निर्मितवानः?
स्वर्णकारः अर्थात् स्वर्णकारः स्वर्णालङ्काराणि करोति। अहं जानामि अलङ्कारः नारीणां भूषणम्। एतत् चित्रे अहं पश्यामः एकस्मिन् स्त्री अर्थात् नारी स्वर्ण अलङ्काराणि क्रय करोति। पादुकः कः निर्माणं करोति? चर्मकारः अर्थात् चर्मकारः पादुकं करोति। पादुकं वयं व्यवहारः करोति पत्यः। धन्यवादः।